ॐ ओंकारो बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वातीतं गगनसदृशं तत्त्वं अस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंधारु ब्रह्ममूर्ति प्रणवतनुदरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगीनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् वृषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराण एकादश स्कंध पंचमोध्याय। भक्तिहीन पुरुष मानकर गति ओ भगवान को पूजा विधिर वर्णना। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमकल्पतरोर्गलितं फलं सुखमुखादमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। राजोवाच भगवन्तं हरिप्रायो न भजन्त्यात्मवित्तमः तेषां वशान्तकामानां का निष्ठा विजितात्मनां। चमसोवाच मुखबाहुरुपातेभ्यः पुरुषाश्रमैः सह चत्वारो जगिरे वर्णा गुणैर्विप्रादयः पृथक्। ज येषां पुरुषं साक्षात् आत्मप्रभमईश्वरं न भजन्त्यहं वदानन्ति स्थानाद्भ्रष्टाः पतन्त्यः। दूरे हरिकथाः केचित् दूरे चाच्युतकीर्तनः स्त्रियः शूद्रादयश्चैव तेनोकम्प्या भवादृशाम्। विप्रो राजन्यवैश्यै च हरेः प्राप्ता पदान्तिकं श्रौतेन जन्मनाथापि मुह्यन्त्याम्नायवादिनः। कर्मण्य कोविदः स्तब्धः मूर्खाः पण्डितमानिनः वदन्ति चाटुकान् मूढा जयामाध्वगिरोत्सुकाः। रजसा घोरसङ्कल्पा कामुका हिमन्यव दाम्भिका मानिनः पापा व्यसन्त्यच्युतप्रियान्। वदन्ति ते अन्योन्यम् उपासितस्त्रियो गृहेषु मैथुन्यपरेषु चाशिष जजन्त्यसृष्टान् अभिधानदक्षिणं कृत्यै परं घ्नन्ति पशुनत्तद्वयः। श्रिया विभूत्याभिजनेन विद्याया
त्यागेन रूपेण बलेन कर्मणा जातस्मयेनान्धधियः सहेश्वरान् सतो अवन्यन्ति हरिप्रियान् खलाः सर्वेषु स्वस्वत्वभृतस्त्वस्थितं यथा कमात्माम् अनभीष्टवीश्वरं वेदोपगीतं च न शृण्वते बुधा मनोरथानां प्रवदन्ति वार्तया लोके व्यवायां विषमज्यसेवा नित्यास्तु जन्तोर्न हि तत्र चोदना व्यवस्थितिस्तेषु विवाहयज्ञ सुराग्रहीरासु निवृत्तिरिष्टात् धनं च धर्मैकफलं यतो वै ज्ञानं स विज्ञानम् अनुप्रसन्ति गृहेषु युञ्जन्ति कळेवरस्य मृत्युं न पश्यन्ति दुरन्तवीर्यम् यद्घ्राणभक्षो विहितः सुराय तथा पशोरालभनं न हिंसा एवं व्यवाय प्रजया नरत्या इमं विशुद्धं न विदुः स्वधर्मम् जेतो निवेदितो स्तब्धा सदभिमानिनः पशून् गृह्यन्ति विस्तब्धाः कृत्य खादन्ति ते च तान् द्विषन्तः परकायेषु स्वात्मानां हरिमीश्वरं मृतके सानुबन्धेऽस्मिन् बधस्मेह पतन्त्यधः जे कैवल्यम् असम्प्राप्ता जे चातीश्चाचमूढतां त्रैवर्गिका क्षणिका आत्मानं घातयन्ति ते एत आत्महरो सन्ता अज्ञाने ज्ञानमानिनः सिदन्त्य कृतकृत्या वै कालोध्वस्तमनोरथा हित्वात्याया सरचिता गृहापत्य श्रुत्य तमो विसन्त्य निच्छन्तो वासुदेव पराङ्मुखा राजोवाच कस्मिन् काले स भगवान् किं वर्णः कीदृशे नृभिः नाम्ना वा केन विधिना पूज्यते तदिहोच्यतम् करभाजन उवाच कृतं त्रेता द्वापरं च कलिरित्येषु केशव नानावर्णाभिधाकारो नानैव विधिनेज्यते कृते शुक्लश्चतुर्बाहुर्जटिलो बहुलाम्बरः कृष्णादीनोपवीताख्यान् बिभ्रद्दण्डकमण्डलो मनुष्यस्तु तदा सन्ता निर्वैरा सुहृदः समाः जजन्ति तपसा देवं समेन च दमेन च हंसः सुपर्णवैकुण्ठो धर्मयोगेश्वरो मळ ईश्वरः पुरुषो व्यक्तः परमात्मेति गीयते त्रेतायां रक्तवर्णासौ चतुर्बाहुस्त्रिमेकळ हिरण्यकेशस्त्रयात्मा सुबाहुः सुवाद्युभक्न तं तदा मनुजा देवं सर्वदेवमयं हरिं जयन्ति विद्यया त्रया धर्मिष्ठा ब्रह्मवादिनः विष्णुर्यज्ञः कृष्णिगर्भ सर्वदेव उरुक्रम वृषा कपिर्जयन्तश्च उरुग इतीर्यते द्वापरे भगवान् वाञ्छामः पीतवासा निजायुध श्रीवत्साधिभिरङ्कैश्च लक्षणैरुपलक्षितः तं तदा पुरुषं मर्त्या महाराजोपलक्षणं जजन्ति वेदतन्त्राभ्यां परं जिज्ञासवो नृप नमस्ते वासुदेवाय नमः संकर्षणाय च प्रद्युम्नाय निरुद्धाय तुभ्यं भगवते नमः नारायणाय ऋषये पुरुषाय महात्मने विश्वेश्वराय विश्वाय सर्वभूतात्मने नमः इति द्वापरौर्भिः स्तुवन्ति जगदीश्वरं नानातन्त्रविधानेन कलावपि यथा शृणु कृष्णवर्णं त्विषा कृष्णं साङ्गोपाङ्गस्त्रपार्षदं
जज्ञे संकीर्तनप्रायै जजन्ति हि सुमेधसः ध्येयं सदा परिभवग्नमभीष्टदोहं तीर्थास्पदं शिवविरञ्चिनुतं शरण्यं भृत्यार्तिहं प्रणतपालभवाब्धिपूतं वन्दे महापुरुषते चरणारविन्दं त्यक्त्वा सुदुष्टजसुरेस्थितराजलक्ष्मीं धर्मिष्ठ आर्यवचसा जदगादरण्यं मायामृगं मृगं द्वैतेप्सितमन्नुधावत् वन्दे महापुरुषते चरणारविन्दम् एवं युगानुरूपाभ्यां भगवान् युगवर्तिभिः मनुजैर्युज्यते राजन् श्रेयसामीश्वरो हरिः कलिं सभाजयन्त्यार्या गुणाज्ञा सारभागिनः यत्र संकीर्तनेनैव स्वर्गः सर्वस्वार्थो विलभ्यते न ह्यतः परमो लाभो देहिनां भ्राम्यतां यतो विन्देत परमां शान्तिं नश्यन्ति संस्कृतिः कृतादिषु प्रजाराजन् कलाविच्छन्ति सम्भवं कलौ खलौ भविष्यन्ति नारायणपरायणाः क्वचित् क्वचिन् महाराज द्रविडेषु च भूरिश ताम्रपर्णी नदी यत्र कृतमाला पयस्विनी कावेरी च महापुण्या प्रतीची च महानदी ये पिबन्ति जलं तासां मनुजा मनुजेश्वर प्रायो भक्ता भगवती वासुदेवे अमलाशया देवर्षि भूताप्तनॄणां पितॄणां न किङ्करो नायं नृणेन राजन् सर्वात्मना शरणं शरण्यं गतो मुकुन्दं परिहृत्य कर्तन् स्वपादमूलं भजतः प्रियस्य त्यक्तान्यभावस्य हरिः परेश विकर्म यत्पतितं कथञ्चित् धुनोति सर्वं हृदि सन्निविष्टः नारद उवाच धर्मान् भागवतान्निथं श्रुत्वाथ मिथिलेश्वर जायन्ते यान् मुनिन् प्रीतः सोपाध्यायो य पूजयत् ततोऽन्तर्दधिरे सिद्धाः सर्वलोकस्य पश्यत राजा धर्मानुपातस्थं नवाप परमां गतिम् त्वमप्येतान् महाभाग धर्मान् भागवतान् श्रुतान् आस्थित श्रद्धया युक्तो निस्सङ्गो दास्यसे परम् युवयो खलु दम्पत्योर्यशसा पूरितं जगत् पुत्रतामगमज्जदा वा भगवानीश्वरो हरिः दर्शनालिङ्गनालापैः शयानासनभोजनैः आत्मा वां पावितः कृष्णे पुत्रस्नेहं प्रकुर्वतः वैरेण नृपतय शिशुपालपुण्ड्र साल्वादयो गतिविलासविलोकनाद्यैः ध्यायन्त आकृतधिय शयनासनादौ तत्साम्यमां पुरनुर रक्तधियः पुनः किम् मापत्यबुद्धिमकृथा कृष्णे सर्वात्मनीश्वरे माया मनुष्यभावेन गूढैश्वर्योपरे व्यये भूभारासुरराजन्य हन्तवे गुप्तये सताम् अवतीर्णस्य निर्वृत्य जसलोके वितन्यते श्रीशुक उवाच एतत् श्रुत्वा महाभागो वसुदेवतिविस्मितः देवकी च महाभागा जहतुर्महात्मनः इतिहासम् इमं पुण्यं धारयेज्जः समाहित स विधूयेह समलं ब्रह्म भूयाय कल्पते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे पंचमो अध्यायः भीमस्यापि रणे भङ्गो मुने अपि मति भ्रमं यदि शुद्धं अशुद्धं वा
मम दोषः न विद्यते। श्रीकृष्णार्पणमस्तु। श्रीकृष्णार्पणमस्तु। श्रीकृष्णार्पणमस्तु।